साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। तत्र द्रव्याणि पृथिवी अप्तेजो वायुवाकाश कालदिकात्ममनांसि नवैव। तत्र द्रव्याणि पृथिव्यप्तेजो वायुवाकाश कालदिगात्ममनांसि नवैव। इतः पूर्वं पदार्थाः सप्तधा विभक्ताः। तत्र नाम सप्तसु पदार्थेषु मध्ये द्रव्याणि नवैव सन्ति। तानि कानि द्रव्याणि इत्युक्तौ पृथिवी, जलं, तेजः, वायुः, आकाशं, कालः, दिक्, आत्मा, मनः इति आहत्य नव द्रव्याणि सन्ति इति तर्कसङ्ग्रहः वाक्यार्थः। इदानीं न्यायबोधिनी पठ्यते। द्रव्याणि विभजते पृथिवी इति ननु अन्धकारस्य दशमद्रव्यस्य सत्वात् कथं नवैव। तथा हि नीलं तमच्चलति इति प्रतीतेः नीलरूप आश्रयत्वेन क्रियाश्रयत्वेन च द्रव्यत्वं सिद्धम्। न च क्लुप्तद्रव्येषु अन्तर्भावात् कुतः दशमद्रव्यत्वम् इति वाच्यम्। अत्र यथा पूर्वं सप्त एव पदार्थाः इति अस्माभिः यदा उक्तं तदा पूर्वपक्षिणां प्रश्नः आसीत्, शक्तिः इति अतिरिक्तः पदार्थः अस्ति, कथं सप्त एव पदार्थाः इति यथा पूर्वं प्रश्नः आसीत् तथैव इदानीमपि पूर्वपक्षी शङ्कते। अत्र भवद्भिः नवैव द्रव्याणि इति अङ्गीकृतं, परन्तु तमः इति एकं द्रव्यमस्ति, तर्हि कथं नवैव द्रव्याणि इति पूर्वपक्षिणां प्रश्नः। अत्र पूर्वपक्षिणः सन्ति मीमांसकाः। तमः द्रव्यम् इति किञ्चित् अस्ति, अतिरिक्तं द्रव्यं किञ्चित् अस्ति, कथं नव एव द्रव्याणि इति मीमांसकानां प्रश्नः। इदानीं तत्र नैयायिकानां प्रश्नः, कथं तत्र तमः द्रव्यमिति कथं सिद्धम् इति चेत् तैः अत्र अनुमानं प्रयुज्यते। तमः द्रव्यं नीलरूपवत्वात्, यथा नीलघटः। अत्र कश्चन विशेष अभ्यासः करणीयः वर्तते। यदा यदा अनुमानप्रयोगः क्रियते अस्माभिः तत्र सम्यक् किञ्चित् अवधानं दातव्यमस्ति। तत्र चत्वारः विषयाः अस्माभिः ज्ञातव्याः सन्ति। यथा पर्वतः वह्निमान् धूमात् यथा महानसम् इति उच्यते। तत्र अस्माभिः चत्वारः विषयाः ज्ञातव्याः। प्रथमतः पक्षः कः, साध्यं किं, हेतुः कः, दृष्टान्तः कः इति इमे चत्वारः विषयाः ज्ञातव्याः सन्ति। प्रकृते पर्वतः पक्षः, प्रकृते नाम पर्वतः वह्निमान् धूमात् यथा महानसम् इति अनुमानप्रयोगः क्रियते।
तत्र पक्षकः पर्वतः, साध्यं वह्निः, हेतुः धूमः, दृष्टान्तः महानसः इति आदौ अयं विषयः अस्माभिः अभ्यसनीयः। अनन्तरं दृष्टान्ते महानसे हेतुः धूमः अस्ति वा न वा इति पर्यालोचनीयम्। अस्ति चेत् समीचीनं, तद् अस्ति इति समन्वयः करणीयः। अनन्तरं साध्यं वह्निः दृष्टान्ते महानसे वर्तते वा इति अस्माभिः अवलोकनीयं। सोऽपि साध्यपदार्थः वह्निः महानसे अस्ति इति समन्वयः करणीयः इति आदौ हेतुसाध्ययोः दृष्टान्ते समन्वयः करणीयः इति द्वितीयः विषयः। पश्चात् तृतीयः विषयः उच्यते पक्षे पर्वते हेतुरस्ति वा न वा इति अवलोकनीयम्। यदि अस्ति इति ज्ञातं तर्हि अवश्यं तत्र साध्यमपि वर्तते इति अस्माभिः अनुमातव्यम्। एतदेव अनुमानप्रकारस्य समन्वयः। अनुमानं प्रयोगः यत्र यत्र क्रियते तत्र सर्वत्रापि अयमेव समन्वयप्रकारः अस्माभिः अनुसन्धेयः वर्तते। तर्हि प्रकृतमनुसरामः। इदानीं मीमांसकैः तमः द्रव्यम् अतिरिक्तं द्रव्यम् अस्ति, कथं नव एव द्रव्याणि भवद्भिः उक्तानि इति मीमांसकानां प्रश्नः। तत्र नैयायिकानां प्रश्नः आसीत् तमः इति द्रव्यमिति कथं सिद्धं, तमः द्रव्यमिति कथं सिद्धम् इति प्रश्नः। तत्र तैः अनुमानप्रयोगः क्रियते। तमः द्रव्यं नीलरूपवत्वात्, यथा नीलघटः। पुनरेकवारम् उच्यते तमः द्रव्यं नीलरूपवत्वात् यथा नीलघटः। अत्रापि अनुमानप्रयोगः किञ्चित् सम्यक् ज्ञातव्यः। किं प्रथमः विषयः कः? अत्र चत्वारः विषयाः सन्ति इति ज्ञातव्यं। के विषयाः? पक्षकः इति आदौ ज्ञातव्यं। प्रकृते पक्षकः तमः, साध्यं द्रव्यत्वं, हेतुः नीलरूपवत्वं, नीलरूपवत्वं नाम नीलरूप आश्रयत्वं, नीलरूप आधारत्वम् इति अर्थः। अत्र हेतुः नीलरूपवत्वं, दृष्टान्तः नीलघटः। अत्र दृष्टान्ते नीलघटे हेतुरस्ति वा न वा इति अवलोकनीयम्। अस्ति चेत् समन्वयः करणीयः। दृष्टान्ते नीलघटे नीलरूपवत्वं, नीलरूप आश्रयत्वं वर्तते। एवमेव दृष्टान्ते नीलघटे द्रव्यत्वमपि वर्तते इति हेतुसाध्ययोः दृष्टान्ते आदौ समन्वयः करणीयः इति द्वितीयः विषयः जातः। तृतीयः विषयः पक्षे तमसि नीलरूपवत्वम् अस्ति इत्यस्मात् हेतोः किं सिद्ध्यति? द्रव्यत्वं सिद्ध्यति, द्रव्यत्वम् अनुमीयते। तस्मात् तमः द्रव्यम् इति सिद्धम्। तर्हि तमसः अतिरिक्तद्रव्यस्य सत्त्वात् कथं नवैव द्रव्याणि भवद्भिः उक्तानि इति मीमांसकानाम् आक्षेपः। एवमेव प्रकारान्तरेण तमसः द्रव्यत्वं साधयति। द्वितीयमनुमानम् इति तात्पर्यं। तमः द्रव्यं क्रियाश्रयत्वात्, तमः द्रव्यं क्रियाश्रयत्वात् यथा घटः। अत्रापि पक्षकः, साध्यं किं, हेतुः कः इति अस्माभिः अनुसन्धेयं। पक्षः तमः, साध्यं द्रव्यत्वं, हेतुः क्रियाश्रयत्वम्।
दृष्टान्तः घटः। दृष्टान्ते घटे क्रियाश्रयत्वम् इदानीं वर्तते। क्रियाश्रयत्वं दृष्टान्ते घटे वर्तते। कथं वर्तते इत्युक्तौ घटः पतति, घटः एवं चलति इति एवम् अस्माकम् अनुभवः वर्तते। तथा च क्रियाश्रयत्वं न्यूनातिन्यूनं पतति, घटः पतत्येव। तथा च पतनरूपक्रियाश्रयत्वं घटे वर्तते इति क्रियाश्रयत्वं हेतुः घटे वर्तते इति समन्वयः। तत्रैव घटे साध्यं द्रव्यत्वमपि वर्तते। घटो द्रव्यम् इत्यस्माकम् अनुभवः। तथा च दृष्टान्ते घटे हेतुसाध्ययोः समन्वयः जातः। एवमेव प्रकृतपक्षे तमसि क्रियाश्रयत्वं वर्तते। कथं वर्तते इति चेत् तत्र पक्षे तमसि पूर्वोक्त अनुमाने यः हेतुः उक्तः नीलरूपवत्वम्, इदानीं यदुक्तम् अनुमानं तस्मिन् अनुमाने हेतुः क्रियाश्रयत्वं यदुक्तं हेतुद्वयमपि तमसि कथं वर्तते इति कश्चन प्रश्नः उदेति अस्माकं। तत्र समाधानार्थम् उक्तम् एतत् नीलं तमच्चलति इति अस्माकं प्रात्यक्षिकः अनुभवः, प्रत्यक्षात्मकः अनुभवः पामराणामपि विद्यते। किं नीलं तमः चलति इति अबाधितः प्रत्यक्षात्मकः अनुभवः वर्तते। तादृश अनुभवप्रमाणात् तमसि नीलरूपवत्वं क्रियाधारत्वं च सिद्धं। तथा च पक्षे तमसि क्रियाश्रयत्वरूपहेतोस्तत्वात् तमसः द्रव्यत्वं सिद्ध्यति इति एतावता नीलरूप आश्रयत्वेन क्रियाश्रयत्वेन च तमसः द्रव्यत्वं व्यवस्थापितं मीमांसकैः। तथा च तमः इति द्रव्यं किञ्चिदस्ति, तर्हि कथं भवद्भिः नवैव द्रव्याणि उक्तानि इति तेषां प्रश्नस्य अभिप्रायः। तत्र नैयायिकः पृच्छति, अस्तु भवता महता प्रयासेन तत्र तमसः द्रव्यत्वं साधितं, तमसः द्रव्यत्वं सिद्धं चेदपि तत् तमः क्लुप्तद्रव्येषु एव अन्तर्भवति इति वयं ब्रूमः इति नैयायिकः कथयति। तदपि मीमांसकेन निराक्रियते। तमसः द्रव्यस्य क्लुप्तेषु द्रव्येषु कुत्रापि अन्तर्भावः न सम्भवति इति उच्यते। एकवारं पङ्क्तिः पठ्यते, ततः परम् अर्थः अत्र प्रतिपाद्यते। ननु अन्धकारस्य दशमद्रव्यस्य सत्वात् कथं नवैव इति, तथा हि नीलं तमच्चलति इति प्रतीतेः नीलरूप आश्रयत्वेन क्रियाश्रयत्वेन च द्रव्यत्वं सिद्धं। द्रव्यत्वं सिद्धं नाम अनुमितम्। अत्र अनुमानप्रयोगः अस्माभिः अनुसन्धेयः। तदुपरि न च क्लुप्तद्रव्येषु अन्तर्भावात् कुतः दशमद्रव्यत्वम् इति वाच्यम्। नैयायिकानां प्रश्नः अयं। कः प्रश्नः? तमः द्रव्यम् इति सिद्धं भवतु नाम तमसः द्रव्यत्वे सिद्धे क्लुप्तेष्वेव नवसु द्रव्येषु अस्माभिः तमसः अन्तर्भावः क्रियते। कथं दशमद्रव्यम् इति अतिरिक्तं द्रव्यम् इति किमर्थं वक्तव्यम् इति नैयायिकानां प्रश्नः। तद् निराक्रियते मीमांसकेन। तथा क्लुप्तद्रव्येषु नवसु द्रव्येषु तमसः अन्तर्भावः न भवति। तत् कथमुच्यते चेत् तत्र अनुमानानि सन्ति। पठ्यते, पङ्क्तिः पठ्यते, पश्चात् अनुमानादिकम् उच्यते। तमसः रूपवत्वात् आकाशादिपञ्चकस्य
वायोश्च नीरूपत्वात् न तेषु अंतर्भावः। तमसः निर्गन्धत्वात् पृथिव्याः गन्धवत्वात् न पृथिव्याम् अंतर्भावः। तमसः निस्पर्शत्वात् जलतेजसोः शीतोष्णस्पर्शवत्वात् न तयोः अंतर्भावः। तस्मात् तमसः दशमद्रव्यत्वं सिद्धम् इति चेत् एतावत्पर्यन्तं मीमांसकानां पूर्वपक्षः। आहत्य इदानीं नवद्रव्याणि अस्माभिः चिन्तनीयानि। एकैकस्मिन्नपि द्रव्ये न अन्तर्भवति इति वक्तव्यम्। तत्र आदौ एवं विभागः क्रियते। आकाशादिपञ्चकम् अथवा वायुः, आकाशं, कालः, दिक्, आत्मा, मनः इति इमानि षट् द्रव्याणि अपि रूपरहितानि द्रव्याणि। इमानि षट् द्रव्याणि रूपरहितानि द्रव्याणि इति उच्यते। तथा च प्रकृते तमः न वायुवादिषु नाम क्रमेण एकैकमपि अनुमानं वक्तव्यम्। इदानीम् एकैकमेव अनुमानम् उच्यते। तमः न वायुवनन्तर्भूतं रूपशून्यत्वात्। तमः न वायुवनन्तर्भूतं नीलरूपवत्वात्। तमः न वायुवनन्तर्भूतं नीलरूपवत्वात् यथा नीलघटः। इदानीं नीलघटे दृष्टान्ते हेतुः नीलरूपवत्वम् अस्ति। नीलघटस्य कुत्र अन्तर्भवति? पृथिव्याम् अन्तर्भवति, न वायौ अन्तर्भवति। वायौ नान्तर्भवति इत्यस्य अयमर्थः न वायुवात्मकः इति तात्पर्यं। नीलघटः पृथिव्यात्मकः भवति, न वायुवात्मकः। तर्हि तमः न वायुवात्मकं नीलरूपवत्वात् यथा नीलघटः। तमः न आकाशात्मकं नीलरूपवत्वात् यथा नीलघटः। तमः न दिगात्मकं नीलरूपवत्वात् नीलघटः इति एवमेव अस्माभिः वायुवादि षड्द्रव्य अनन्तर्भूतत्वं साधनीयं। तमः न वायुवादि षड्द्रव्य अनन्तर्भूतं, न वायुवादि षड्द्रव्य अन्तर्भूतं। तमः न वायुवादि षड्द्रव्य अन्तर्भूतं नीलरूपवत्वात् यथा नीलघटः इत्यनुमानेन किं सिद्धं? तमसः वायुवादि षड्द्रव्य अनात्मकत्वं सिद्धम्। इत्युक्तौ तमः वायौ नान्तर्भवति, आकाशे नान्तर्भवति, दिशि नान्तर्भवति, काले नान्तर्भवति, आत्मनि नान्तर्भवति, मनसि च नान्तर्भवति इति अत्र तात्पर्यम्। तथा च पुनरेकवारं तद् अनुमानम् उच्यते। तमः न वायुवादि अन्तर्भूतं नीलरूपवत्वात् यथा नीलघटः। यदा यदा अनुमानप्रयोगः क्रियते तदा पूर्वोक्तचत्वारः विषयाः अनुसन्धेयाः। के? पक्षः कः, साध्यं किं, हेतुः कः, दृष्टान्तः कः। द्वितीयः विषयः दृष्टान्ते हेतुसाध्ययोः समन्वयः द्रष्टव्यः। तृतीयः विषयः पक्षे हेतुरस्ति वा न वा इत्यपि अनुसन्धेयम्। चतुर्थः विषयः पक्षे हेतुरस्ति चेत् साध्यम् अवश्यं सिद्ध्यति इति प्रतिपादनीयम्। तथा च प्रकृते दृष्टान्ते नीलघटे नीलरूपवत्वम् अस्ति, वायुवादि अनन्तर्भूतत्वं च वर्तते इति हेतुसाध्ययोः समन्वयः जातः।
एवमेव प्रकृतपक्षे तमसि नीलरूपहेतोः सत्त्वात् वायुवादि अनन्तर्भूतत्वं सिद्ध्यति इति अत्र षड्द्रव्य अनात्मकत्वं तमसः विद्यते इति व्यवस्थापितं मीमांसकैः। इतोपि अवशिष्टानि द्रव्याणि त्रीणि सन्ति। तत्र कानि त्रीणि द्रव्याणि? पृथिवी, जलं, तेजः। इदानीं तमः न पृथिव्यात्मकं, तमः न पृथिव्यात्मकं गन्धशून्यत्वात् यथा जलम्। अत्र पक्षः तमः साध्यं पृथिव्यनन्तर्भूतत्वम् अथवा पृथिवीत्वाभावः अथवा पृथिव्यात्मकत्वाभावः इति उच्यते। तमः न पृथिवी गन्धशून्यत्वात्। दृष्टान्तः जलं। यथा दृष्टान्ते जले हेतुः गन्धशून्यत्वम् अस्ति, तथैव साध्यं पृथिवीत्वाभावोऽपि अस्ति। तथैव प्रकृतपक्षे तमसि गन्धशून्यत्वरूपहेतोस्तत्त्वात् पृथिवीत्वाभावः सिद्ध्यति इति अनेन अनुमानेन किं सिद्धं? तमसः पृथिवीत्वाभावः सिद्धः। अनन्तरं तावता किं जातं? तमः पृथिव्यां नान्तर्भवति इति सिद्धम्। इदानीं जले अन्तर्भवति वा तमः इति चेत् तदपि न भवति। कुतः? तमः न जलात्मकं शीतस्पर्शाभावात्। यथा घटः, दृष्टान्ते घटे शीतस्पर्शाभावः हेतुः वर्तते। एवमेव जलात्मकत्वाभावः जलत्वाभावः वर्तते। तथैव प्रकृतपक्षे तमसि शीतस्पर्शाभावरूपहेतोस्तत्त्वात् जलत्वाभावरूपं साध्यं सिद्ध्यति। अर्थात् तमः जले नान्तर्भवति इति सिद्धम्। एवमेव तमः तेजसि अपि नान्तर्भवति। तत्र अनुमानप्रयोगः इत्थम्। तमः न तेजः, तमः न तेजः उष्णस्पर्शाभावात्। यथा घटः, दृष्टान्ते घटे उष्णस्पर्शाभावरूप हेतोः सत्त्वात् यथा साध्यमपि तत्र वर्तते। किमस्ति? तेजोभिन्नत्वं यथा दृष्टान्ते नीलघटे वर्तते, तथैव प्रकृतपक्षे तमसि उष्णस्पर्शाभावरूपहेतोः तमसि तेजोभिन्नत्वं सिद्ध्यति। तथा च तमः न तेजोरूपम् इत्यपि सिद्धं। तथा च आहत्य 9 द्रव्येषु तमः नान्तर्भवति। क्लुप्तानि यानि 9 द्रव्याणि सन्ति तदात्मकं न भवति तमः इति तु सिद्धं। तथा च अतिरिक्तं द्रव्यं जातम् इदानीं तमः। तत्र परिशेषानुमानम् इति किञ्चित् अनुमानम् उच्यते। तमः 10मं द्रव्यं क्लिप्त 9 द्रव्य अनन्तर्भूतत्वे सति द्रव्यत्वात् यन्नैवं तन्नैवं यथा पृथिवी। तमः 10मं द्रव्यं क्लुप्तद्रव्य अनन्तर्भूतत्वे सति क्लुप्त 9 द्रव्य अनन्तर्भूतत्वे सति द्रव्यत्वात् यन्नैवं तन्नैवं यथा पृथिवी। अत्र दृष्टान्ते इदानीम् इदञ्च अनुमानं व्यतिरेक्य अनुमानम् इति उच्यते। अन्वयी अनुमाने किं वर्तते इत्युक्तौ यत् दृष्टान्ते हेतुरस्ति वा साध्यमस्ति वा इति अनुसन्धेयं। व्यतिरेक्यानुमानस्थले दृष्टान्ते साध्याभावः अस्ति वा हेत्वभावः अस्ति वा इति अस्माभिः द्रष्टव्यम्। कालान्तरे
सन्दर्भान्तरे व्यतिरेक्यानुमानं नाम किम् इति विषयः तत्र निरूप्यते। तथा च इदानीं किं सिद्धम् इत्युक्तौ तमः दशमं द्रव्यम् इति सिद्धं। तथा च तमसः दशमद्रव्यस्य सत्त्वात् कथं नवैव द्रव्याणि इति मीमांसकानां पूर्वपक्षः। पुनरेकवारं पङ्क्तिः पठ्यते। ननु अन्धकारस्य दशमद्रव्यस्य सत्त्वात् कथं नवैव इति तथा हि नीलं तमश्चलति इति प्रतीतेः नीलरूप आश्रयत्वेन क्रियाश्रयत्वेन च द्रव्यत्वं सिद्धम्। न च क्लुप्तद्रव्येषु अंतर्भावात् कुतः दशमद्रव्यत्वम् इति वाच्यम्। तमसः रूपवत्वात् आकाशादिपञ्चकस्य वायोश्च नीरूपत्वात् न तेषु नाम आकाशादिपञ्चकेषु वायौ च अंतर्भावः न इति तात्पर्यम्। अनन्तरं तमसः निर्गन्धत्वं नाम गन्धशून्यत्वं। तमसः गन्धशून्यत्वात् निर्गन्धत्वात् पृथिव्याः गन्धवत्वात् न पृथिव्याम् अंतर्भावः। तमसः निस्पर्शत्वात् जलतेजसोः शीतोष्णस्पर्शवत्वात् न तयोः नाम जलतेजसोः अंतर्भावः। तस्मात् तमसः दशमद्रव्यत्वं सिद्धम् इति चेत् न इति इतः परं तमः दशमं द्रव्यं न भवति। स च अभावात्मकः पदार्थः अभावे एव अंतर्भवति इति व्यवस्थाप्यते। अत्र स्थापयामः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।